इंदुसारहारधवला या शुभ्रवस्त्रावृता या ब्रह्माच्युतशङ्करप्रभृतिभिः दैवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहां शुक्लां ब्रह्मविचारसारपदमां माध्यं जगत्यापनी नमस्ते अहमस्मि हिमांशु इदानीं DSCC 6 मध्ये भावस्य कस्मात् भावस्य विषयस्य विचारं क्रियते एतस्य अहं वदामि। तनुं रूपं च ज्ञानं च वर्णं चैव बलाबलं प्रकृतिं सुखदुःखं च तनुं भावः विचिन्तयेत्। इदानीं तनुम् इत्युक्ते लग्नभावात् किं विषयस्य विचारणं भवति तस्य अहं वदामि। महर्षि पाराशर उक्तवान् कि तनुं रूपं च ज्ञानं च लग्नभावात् तनुम् इत्युक्ते लग्नं रूपस्य मनुष्य जातकस्य रूपं ज्ञानस्य विचारम् एवं वर्णं चैव बलाबलस्य विचारम् एवं प्रकृतिं सुखदुःखं संसारस्य सुखदुःख जातकस्य कथं प्राप्तं भविष्यति एतस्य सर्वे विचारणं तनुं भावात् क्रियते। अग्रे कुटुम्बं च धनं धान्यं मृत्युजालममत्रिकं धातुरत्नादिकं सर्वं धनस्थानान् निरीक्षयेत्। इदानीं धनं भाव कुटुम्बभाव द्वितीयभावस्य संज्ञा अस्ति। इदानीं द्वितीयभावः कस्य विषयस्य विचारं भवति। कुटुम्बं च धनं धान्यं कुटुम्बस्य परिवारस्य जनाः विचारं धान्यं ऐश्वर्यस्य विचारं मृत्यु एवं मित्रस्य विचारं धातुरत्न सर्वे रत्नस्य विचारं धनं भावः निरीक्षते धनभावस्य क्रियते। विक्रमं भृत्य भ्रात्रादि चोपदेशप्रयाणकं पितृवैमरणं विद्वान् दुश्चिकस्य निरीक्षेत्। तृतीयभावस्य संज्ञा दुश्चिकस्य संज्ञा तृतीयभावस्य कथ्यते। एवं विक्रमं भृत्य भ्रात्रादि भृत्य इत्युक्ते नौकर भ्रात्रादि भ्राता भगिनी विचारं तृतीयभावात् क्रियते। एवं चोपदेशः एवं बान्धव पितृवैमरणं विद्वान् मरणस्य विचारम् एवं दुश्चिक विद्वान् जातकः कथं ज्ञानम् अर्जितं करोति एतस्य विचारं तृतीयभावात् क्रियते। एवं दुश्चिकस्य तृतीयभावस्य संज्ञा भवति। बान्धवान् इति ज्ञानानि मातृसौख्यादिकान्यपि मातृसौख्यादिकानि निधिक्षेत्रज्ञानादिकं तुर्यात् विचारयेत्। चतुर्थभाव वाहनस्य विचार क्रियते मातृविचारं क्रियते बान्धव विचारं क्रियते मातृसौख्यस्य विचारं तृतीयभावात् क्रियते। एवं निधि इत्युक्ते धनस्य क्षेत्रं कस्मात् विषये अग्रे भविष्यति भविष्यकाले गृहारामान् तुर्यात् विचारयेत्। चतुर्थभावात् क्रियते वाहनस्य विचारं क्रियते। एवं यन्त्रं मन्त्रं तथा विद्यां बुद्धेश्चैव प्रबन्धकं पुत्रराज्याभिवंशादीन् पश्येत् पुत्रालयात् बुधः। पारशर उक्तवान् कि यन्त्र मन्त्र तन्त्रस्य विचारं पंचमभावात् क्रियते। पुत्रस्य विचारं पुत्रस्थानः पंचमभावः कथ्यते। अग्रे षष्ठं मातुलं मृत्युशङ्काश्च शत्रुंश्चैव वनादिकां सपत्नीमात्रं चापि शत्रुस्थानान् निरीक्षेत्। षष्ठं भावस्य शत्रुसंख्या रोगस्य विचारम् एवं मातुलस्य मृत्युविचारं मातुलस्य स्वास्थ्यस्य विचारं कथं भवति एतस्य विचारं व्रणस्य विचारं जन्मात् यज्जन्मस्य अग्रे कथं व्रणं यदि भविष्यति वा न भविष्यति वा एतस्य विचारं सर्वे षष्ठभावात् क्रियते।
एवं सप्तमभावात् मातुलं मृत्युसिंहौ जायामध्यं प्रयाणं च पदार्थं वर्णकक्रियां मरणं च स्वदेहस्य जायाभावानिरीक्षते। सप्तमभावस्य संज्ञा ध्यून् ध्यून् एवं जाया इत्युक्ते पत्नी सप्तमभावस्य कथ्यते। जायामध्यं प्रयाणं च जायस्य जाया मरणं जाय कथं भवति कथं प्राप्तं भवति एतस्य सर्वविचारस्य सुख दुःख विचारं सप्तमभावात् क्रियते। द्वितीय च पदार्थं च वणिकक्रियां वणिक इत्युक्ते व्यापारस्य विचारं क्षम्यतां सप्तमभावात् क्रियते। मरणं च स्वदेहस्य मरणम् अपि सप्तमभावात् विचारं क्रियते कि जातकः कति वर्षाणि जीवनं व्यतीतं करिष्यति एतस्य विचारं सप्तमभावात् क्रियते। जाया भावं निरीक्षते तस्य सर्वे विचारं जायाभावं क्रियते। इदानीम् अहं तन्भावातः सप्तमभावात् फलं विचारं महर्षि पाराशरमति उक्तवान्, किन्तु ऋषि भिन्नं भिन्नं विचारं क्रियते। एतत् अहं महर्षि पाराशर विचार मतेन उक्तवान्। धन्यवादः।